మోకాళ్ళు కీళ్ల నొప్పులకు అద్భుత పరిష్కారం ప్రకృతి ప్రసాదించిన శ్రేష్టమైన ఆయుర్వేద వనమూలికల సమ్మేళనం పెయిన్ గార్డ్ द्रष्टुमप्यागतोरणम् उपागम्य पवित्रामा मगस्त्यो भगवान् ऋषिः राम राम महाबाहो सुगुह्यं सनातनम् येन सर्वान् नरीन् वत्सा समरे विजयिष्यसि आदित्य हृदयम् पुण्यम् सर्वसिद्धृ विनाशनम् जयावहम् जपे नित्यमक्षयम् परमम् शुभम् सर्वमङ्गलमाङ्गल्यम् सर्वपापप्रणाशनम् चिन्ताशोकप्रशमना मयुर्वर्धनमुत्तमम् रश्मिमन्तम् समुद्यन्तम् देवासुर नमस्कृतम् पूजयस्व विवस्वन्तम् भास्करम् भुवनेश्वरम् सर्वदेवतात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पादि हवस्तिभिः एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदत्तालो यमः सोमो ह्यपाम्पतिः नरो बसवः सान्ध्या अश्विनौ मारुतो मनुः वायुर्वह्नि प्रजाः प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा खपस्तिमान् सुवर्णसदृशो भानुः सुवर्णरेता दिवाकरः हरिद्वसा सहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मथन शम्भु सप्ताष्टमार्ताण्डां सुमान् हिरण्यगर्भशिशिरसप्तनो भास्करो रविः अग्निगर्भोदितेः पुत्रा शङ्खः शिशिरनाशनः व्योमनाथस्तमो वेधि रुक्मजु सामपारगः घनवृष्टि रपामित्रो विन्ध्यावीधिप्लवङ्गमः पादपीमण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः नक्षत्र ग्रहतारणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे वास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय
ప్రాణాయామితాత్మని కృతజ్ఞాయ దేవాయ జ్యోతిషాం పతయే నమః సప్తచామీకరాభాయ వగ్నయే విశ్వకర్మణి నమస్తమోగినిఘ్నాయ రవయే లోకసాక్షిణి నాసాయ కేశవైభూతం తథైవ సృజతి ప్రభుః జాయత్యేష తపత్యేష పశ్యత్యేష గభస్తిభిః ఏష సుప్తేషు జాగ్రత్తి భూతేషు పరినిష్ఠతః ఏష చైవాగ్నిహోత్రం చ ఫలం చైవాగ్నిహోత్రిణా వేదాశ్చ కతవశ్చైవ కృతూనాం ఫలమేవ చ యాని కృత్యాని లోకేషు సర్వయేషు ప్రవిః ప్రభుః యేన మాపత్సు కృత్యేషు కాంతారేషు భయేషు చ కీర్తియన్ పురుషః కశ్చిన్నావసీదతి రాఘవ పూజయా స్వైరమేకాగ్రో దేవదేవం జగత్పతిం ఏతత్త్రిగుణితం జప్త్యా యుద్ధేషు విజయిష్యసి అస్మిన్ క్షణే మహాబాహో రావణం త్వం వదిష్యసి ఏవ ముక్త్యా తదాగస్తో జగామ చ యథాగతం ఏతచ్చత్వా మహాదేజ నష్టశోకో భవత్తరా ధారయామాస సుప్రీతో రాఘవః ప్రయతాత్మవాన్ ఆదిత్యం ప్రేక్ష జప్త్యాదు పరం హర్షమవాప్తనవాన్ త్రిరాచమ్య శుచిర్భూత్వా దనురాదాయ వీర్యవాన్ రావణం ప్రేక్ష హృష్టాత్మా యుద్ధాయ సముపాగమన్ సర్వయత్నేన మహతావధే తస్య ధృతోభవత్ అధరవివద నిరీక్ష రామం ముదితమానః పరమం ప్రహృషమాణః నిశీచరపతి సంశయం విదిత్వా సురగణమధ్య గతోత్సర్వరేతి అతో యుద్ధ పరిశ్రాంతం సమరి చింతయా స్థితం రావణం చాగ్రతో దుష్ట్యా యుద్ధాయ సముపస్థితం దైవతేశ్చ సమాగమ్య ద్రష్టుమప్యాగతోరణం ఉపాగమ్య భవిద్రామ మగస్త్యో భగవాన్ ఋషిః రామ రామ మహాబాహో సుగుహ్యం సనాతనం యేన సర్వాన్ నరీన్ వత్స సమరే విజయిష్యసి ఆదిత్య హృదయం పుణ్యం సర్వశత్రు వినాశనం జయావహం జపే నిత్యమక్షయం పరమం శుభం సర్వమంగళమాంగళ్యం సర్వపాప ప్రణాశనం చింతాశోక ప్రశమన మయుర్వర్ధనముత్తమం రశ్మిమంతం సముద్యంతం దేవాసుర నమస్కృతం పూజయస్వ వివస్వంతం భాస్కరం భువనేశ్వరం సర్వదేవతాత్మకోహేశ తేజస్వీ రశ్మిభావనః ఏష దేవాసురగణా లోకాన్ పాదిహవస్తిభిః ఏష బ్రహ్మశ్చ విష్ణుశ్చ శివస్కందః ప్రజాపతిః మహేంద్రో ధనదత్తాలో యమః సోమో హ్యపాంపతిః ఇహలో బసవః
अश्विनौ मारुतो मनुः वायुर्वह्नि प्रजाः प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा खभस्तिमान् सुवर्णसदृशो भानुः सुवर्णरेता दिवाकरः हरिद्वसा सहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मथन शम्भू सप्ताष्टमार्ताण्डां सुमान् हिरण्यगर्भ शिशिर सप्तनो भास्करो रविः अग्निगर्भोदितेः पुत्रा शङ्खः शिशिरनाशनः व्योमनाथस्तमो वेधि रुक्मजु सामपारगः घनवृष्टि रपामित्रो विन्ध्यावीधिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः नक्षत्र ग्रहतारणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे वास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः सप्तचामीकराभाय वग्नये विश्वकर्मणि नमस्तमोऽभिनिघ्नाय रवये लोकसाक्षिणे नासाय केशवैभूतं तथैव सृजति प्रभुः गायत्येष तपत्येष पश्यत्येष गभस्तिभिः एष सुप्तेषु जाग्रति भूतेषु परिनिष्ठतः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा वेदाश्च कतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु रविः प्रभुः येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तियन् पुरुषः कश्चिन्नावसीदति राघव पूजया स्वैरमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एव मुक्त्या तदागस्तो जगाम च यथागतम् एतच्छत्वा महादेज नष्टो मास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्या तु परं हर्षमवाप्तनवान् त्रि
वीराचम्य शुचि भूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागम सर्वयत्नेन महतावधे तस्य द्रुतो भवत् अधरविवद निरीक्ष्य रामं मुदितमानः परमं प्रहुषमाणः निशीचरपति संशयं विदित्वा सुरगण मध्य गतोत्सर्वरेति अतो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाक्रतो दुष्ट्या युद्धाय समुपस्थितं दैवतेश्च समागम्य द्रष्टुमप्यागतोरणम् उपागम्य हविद्राम मगस्त्यो भगवान् ऋषिः राम राम सर्वान् नरीन् वत्सा समरे विजयिष्यसि आदित्य हृदयं पुण्यं सर्वशत्रु विनाशनं जयावहं जपे नित्यमक्षयं परमं शुभं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् शोक प्रशमना मयूर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुर नमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवतात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति हवस्तिभिः एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदत्तालो यमः सोमो ह्यपाम्पतिः नरो बसवः सान्ध्या अश्विनौ मारुतो मनुः वायुर्वह्नि प्रजाः प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा खभस्तिमान् सुवर्णसदृशो भानुः सुवर्णरेता दिवाकरः हरिद्वसा सहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मथन शम्भू सप्ताष्टमार्ताण्डां सुमान् हिरण्यगर्भशिशिरसप्तनो भास्करो रविः अग्निगर्भोदिते पुत्रा शङ्कः शिशिरनाशनः व्योमनाथस्तमो मधु सामपारगः घनवृष्टि रपामित्रो विन्ध्यावीधिप्लवङ्गमः पादपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः नक्षत्र ग्रहतारणा मधिपो नमः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय
सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्तांडाय नमो नमः। ब्रह्मे सानाच्युतेशाय सूर्यायादित्यवर्चसे बास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। सप्तचामीकराभाय वग्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रवये लोकसाक्षिणे। नासाय क्लेश वैभूतं तथैव सृजति प्रभुः। प्रायत्येष तपत्येष पश्यत्येष गभस्तिभिः। येष सुप्तेषु जाग्रति भूतेषु परिनिष्ठतः। येष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा। वेदाश्च कतवश्चैव कृतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वेषु ब्रवीत् प्रभुः। येन मापत्सु कृत्येषु कान्तारेषु भयेषु च। कीर्तियन् पुरुषः कश्चिन्नावसीदति राघव। पूजया स्वैरमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि। एव मुक्त्या तदागस्तो जगाम च यथागतम्। एतच्छत्वा महादेजा नष्टसो मास सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष जप्त्या तु परं हर्षमवाप्तनवान्। त्रिराचम्य शुचिः भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष हृष्टात्मा युद्धाय समुपागमन्। सर्वयत् न महतावधे तस्य द्रुतो भवत्। अधरविवद निरीक्ष रामं मुदितमानः परमं प्रहृषमाणः। निशीचरपति संशयं विदित्वा सुरगणमध्य गतोत्सर्वरेति। श्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दुष्ट्या युद्धाय समुपस्थितं। दैवतेश्च समागम्य द्रष्टुमप्यागतोरणम्। उपागम्य पवित्राम मगस्त्यो भगवान् ऋषिः। राम राम सर्वान्नरीन् वत्स समरे विजयिष्यसि। आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनम्। जयावहं जपे नित्यमक्षयं परमं शुभम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम्। शोक प्रशमना मयूर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं देवासुर नमस्कृतम्। पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं। सर्वदेव
तेजस्वी रश्मि भावनः एष देवासुरगणा लोकान् पाति हवस्तिभिः एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदत्तालो यमः सोमो ह्यपाम्पतिः ननु बसवः सान्ध्या अश्विनौ मारुतो मनुः वायुर्वह्नि प्रजाः प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा खपस्तिमान् सुवर्ण सदृशो भानुः सुवर्ण रेता दिवाकरः हरिद्वसा सहस्रार्ची सप्त सप्तिर्मरीचिमान् तिमिरोन्मथन शम्भु सप्ताष्टमार्ताण्डां सुमान् हिरण्यगर्भ शिशिर सप्तनो भास्करो रविः अग्निगर्भोदितेः पुत्रा शङ्कः शिशिरनाशनः व्योमनाथस्तमो वेधि रुक्मजु सामपारगः घनवृष्टि रपामित्रो विन्ध्यावीधि प्लवङ्गमः पातपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः नक्षत्र ग्रहतारणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे बास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः सप्तचामीकराभाय वग्नये विश्वकर्मणे नमस्तमोघिनिघ्नाय रवये लोकसाक्षिणे नासाय केशवैभूतं तथैव सृजति प्रभुः गायत्येष तपत्येष पश्यत्येष गभस्तिभिः येष सुप्तेषु जाग्रति भूतेषु परिनिष्ठतः येष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा वेदाश्च कतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु रविः प्रभुः येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तियन् पुरुषः कश्चिन्नावसीदति राघवा पूजया स्वैरमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्तम्।
भक्त्या तदागस्तो जगाम च यथागतम्। ये तच्छत्वा महादेजा नष्ट शोको भवत्तरा। धारयामास सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य जप्त्या तु परं हर्षमवाप्तनवान्। त्रिराचम्य शुचिर् भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमन्। सर्वयत्नेन महता वधे तस्य द्रुतो भवत् अधरविवद निरीक्ष्य रामं मुदितमानः परमं प्रहृषमाणः। निशीचरपति संशयं विदित्वा सुरगणमध्यगतो सर्वरेति